श्रीगणेशाय नमः। अथ श्री आपद्दुद्धारक बटुक भैरव अष्टोत्तरशतनाम स्तोत्रम्। ओं ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकः रत्नपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठात् तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाले धूम्रलोचनः अभिरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखिः च त्रिलोकपः त्रिनेत्रनयनो डिम्भः शान्तः शान्तजनः प्रियः वटुको बहुवेश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शूरो हरिणिः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्कर प्रियबान्धवः अष्टमूर्तिर्निधिश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तशिकेशकः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मण्डे च अन्त्रयज्ञोपवीतवान् जिह्मणो मोहनः स्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बले भुग्बले भुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधे कान्तः कामनी वशे जगद्रक्षाकरोऽनन्तो माया मन्त्रोषधीमयः सर्वसिद्धे प्रदो वैद्यः प्रभविष्णुरितेवहे ह्रीं ॐ शिवपार्वती संवादे अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः मया ते कथितं देवे रहस्यं सर्वकामदं य इदं पठति स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन् न रोगेभ्यो भयं भवेत् न च मारी भयं किञ्चिन् न च भूतभयं क्वचित् न शत्रुभ्यो भयं क्वचित् प्राप्नुयान् मानवः क्वचित् पातकेभ्यो भयं नैव यः पठे स्तोत्रमुत्तमं मारी भये राजभये तथा चोराग्निजे भये औतपातिके महाघोरे तथा दुःस्वप्नप्रदर्शने बन्धने च तथा घोरे पठे स्तोत्रमनुत्तमं सर्वप्रशममायाते भयं भैरवकीर्तनात् एकादशसहस्रं तु पुरश्चरणमुच्यते यस्त्रिसन्ध्यं पठेद्देवी संवत्सरमतन्द्रितः स सिद्धिं प्राप्नुयादिष्टां दुर्लभामपि मानवः षड्मासं भूमिकामस्तु जपित्वा प्राप्नुयान्महीं राजशत्रुविनाशार्थं पठेन्मासाष्टकं पुनः रात्रौ वारत्रयं चैव नाशयत्येव शास्त्रवान् जपेन मासत्रयं मर्त्यो राजान् वशमानयेत् धनार्थे च सुतार्थे च दारार्थे चापि मानवः पठेन्मासत्रयं देवे वारमेकं तथा निशे धनं पुत्रं तथा दारान्
प्राप्नुयान्नात्र संशयः। रोगे रोगात् प्रमुच्येत, बद्धो मुच्येत बन्धनात्। भीतो भयात् प्रमुच्येत, तत्तदात्पन्न आपदः। निगडैश्चापि बद्धो यः, कारागृहनिपातितः। शृङ्खलाबन्धनं प्राप्तः, पठेच्चैव दिवानिशम्। यान् यान् समीहते, कामास्तास्तानाप्नोति मानवः। अप्रकाशयं परमं गुह्यं न देयं यस्य कश्चिद्। शुकुलीनाय शान्ताय ऋजवदम्भवर्जिते, दद्यास्तोत्रमिदं पुण्यं सर्वकामफलप्रदम्। य इदं पठते नित्यं धनधान्यमवाप्नुयात्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं। भक्तावासं स्मेरनित्य मायुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं। तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं। लम्बोदरं पञ्चमं च षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम्। नवमं भालचन्द्रं च दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः। न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थे लभते विद्यां, धनार्थे लभते धनं। पुत्रार्थे लभते पुत्रान्, मोक्षार्थे लभते गतिम्। जपेद् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत्, तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। मुदाकरात् मोदकं सदा विमुक्तिसाधकं। कलाधरावतंसकं विलासिलोकरञ्जकम्। अनायकैकनायकं विनाशिते भदैत्यकं। नताशुभासुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं। न मत्सुरारिनिर्जरं नताधिकापदुत्तरम्। सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं। महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं। दरेतरोदरं वरं वरेव वक्रमक्षरम्। कृपाकरं क्षमाकरं मुदाकरं यशस्करं। नमस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं। पुरारिपूर्वनन्दनं सुरारिगर्वचर्वण। प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं। कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकात्मकात्मजं। मचिन्त्यरूपमन्तहीनमन्तराय चिन्तनम्। हृदन्तरे निरन्तरं वसन्तमेव योगिनां। तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। महागणेश पञ्चरत्नमादरेण योन्वहम्।
प्रगायते प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सुचिरात्। ॐ ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकः रत्नपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठात् तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाले धूम्रलोचनः अभिरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाले च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखिः च त्रिलोकपः त्रिनेत्रनयनो डिम्भः शान्तः शान्तजनः प्रियः वटुको बहुवेश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शूरो हरिणिः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करः प्रियबान्धवः अष्टमूर्तिर्निधिश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तसिकेशकः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मण्डे च अन्त्रयज्ञोपवीतवान् जिह्मणो मोहनः स्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बले भुग्बले भुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधे कान्तः कामनी वशे जगद्रक्षाकरोऽनन्तो माया मन्त्रोषधीमयः सर्वसिद्धे प्रदो वैद्यः प्रभविष्णुरितेवहे ह्रीं ॐ शिवपार्वती संवादे अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः मया ते कथितं देवे रहस्यं सर्वकामदं य इदं पठति स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन् न रोगेभ्यो भयं भवेत् न च मारीभयं किञ्चिन् न च भूतभयं क्वचित् न शत्रुभ्यो भयं क्वचित् प्राप्नुयान् मानवः क्वचित् पातकेभ्यो भयं नैव यः पठे स्तोत्रमुत्तमं मारीभये राजभये तथा चोराग्निजे भये औतपातिके महाघोरे तथा दुःस्वप्नप्रदर्शने बन्धने च तथा घोरे पठे स्तोत्रमनुत्तमं सर्वप्रशममायाते भयं भैरवकीर्तनात् 11,000 तु पुरश्चरणमुच्यते यस्त्रिसन्ध्यं पठेद्देवे संवत्सरमतन्द्रितः स सिद्धिं प्राप्नुयादिष्टां दुर्लभामपि मानवः षड्मासं भूमिकामस्तु जपित्वा प्राप्नुयान्महीं राजशत्रुविनाशार्थं पठेन्मासाष्टकं पुनः रात्रौ वारत्रयं चैव नाशयत्येव शास्त्रवान् जपेन मासत्रयं मर्त्यो राजान् वशमानयेत् धनार्थे च सुतार्थे च दारार्थे चापि मानवः पठेन्मासत्रयं देवे
वारमेकं तथा निशे धनं पुत्रं तथा दारान् प्राप्नुयान्नात्र संशयः रोगे रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत तत्तदात्पन्न आपदः निगडैश्चापि बद्धो यः कारागृहनिपातितः शृङ्खलाबन्धनं प्राप्तः पठेच्चैव दिवानिशम् यान् यान् समीहते कामास्तास्तानाप्नोति मानवः अप्रकाशयं परमं गुह्यं न देयं यस्य कश्चित् शुकुलीनाय शान्ताय ऋजवदम्भवर्जिते दद्यास्तोत्रमिदं पुण्यं सर्वकामफलप्रदम् य इदं पठते नित्यं धनधान्यमवाप्नुयात् नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मेरनित्य मायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः विद्यार्थे लभते विद्यां धनार्थे लभते धनं पुत्रार्थे लभते पुत्रान् मोक्षार्थे लभते गतिम् जपेद् गणपतिस्तोत्रं षड्भिर्मासः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरञ्जकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभासुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं नताधिकापदुत्तरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरेव वक्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वण प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकात्मकात्मजं मचिन्त्यरूपमन्तहीनमन्तराय चिन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनां
तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योन्वहम् प्रगायते प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सुचिरात्। ॐ ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकः रत्नपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठात् तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाले धूम्रलोचनः अभिरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखिः च त्रिलोकपः त्रिनेत्रनयनो डिम्भः शान्तः शान्तजनः प्रियः वटुको बहुवेश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शूरो हरिणिः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधिश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तसिकेशकः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मण्डे च अन्त्रयज्ञोपवीतवान् जिह्मणो मोहनः स्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बले भुग्बले भुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधे कान्तः कामनी वशे जगद्रक्षाकरोऽनन्तो माया मन्त्रोषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितिवहे ह्रीं ॐ शिवपार्वती संवादे अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः मया ते कथितं देवे रहस्यं सर्वकामदं य इदं पठति स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन् न रोगेभ्यो भयं भवेत् न च मारीभयं किञ्चिन् न च भूतभयं क्वचित् न शत्रुभ्यो भयं क्वचित् प्राप्नुयान् मानवः क्वचित् पातकेभ्यो भयं नैव यः पठे स्तोत्रमुत्तमं मारीभये राजभये तथा चोराग्निजे भये औतपातिके महाघोरे तथा दुःस्वप्नप्रदर्शने बन्धने च तथा घोरे पठे स्तोत्रमनुत्तमं सर्वप्रशममायाते भयं भैरवकीर्तनात् एकादशसहस्रं तु पुरश्चरणमुच्यते यस्त्रिसन्ध्यं पठेद्देवी संवत्सरमतन्द्रितः स सिद्धिं प्राप्नुयादिष्टां दुर्लभामपि मानवः षड्मासं भूमिकामस्तु जपित्वा प्राप्नुयान्महीं राजशत्रुविनाशार्थं पठेन्मासाष्टकं पुनः रात्रौ वारत्रयं चैव नाशयत्येव शास्त्रवान् जपेन मासत्रयं मर्त्यो
राजान् वशमानये धनार्थे च सुतार्थे च दारार्थे चापि मानवः पठेन् मासत्रयं देवे वारमेकं तथा निशे धनं पुत्रं तथा दारान् प्राप्नुयान्नात्र संशयः रोगे रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत तत्तदात्पन्न आपदः निगडैश्चापि बद्धो यः कारागृहनिपातितः शृङ्खलाबन्धनं प्राप्तः पठेच्चैव दिवानिशम् यान् यान् समीहते कामास्तास्तानाप्नोति मानवः अप्रकाशयं परमं गुह्यं न देयं यस्य कश्चिद् शुकुलीनाय शान्ताय ऋजवदम्भवर्जिते दद्यास्तोत्रमिदं पुण्यं सर्वकामफलप्रदम् य इदं पठते नित्यं धनधान्यमवाप्नुयात् नारद उवाच प्रणम्य शिरसा देवं गौरे पुत्रं विनायकं भक्तावासं स्मेरनित्य मायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः विद्यार्थे लभते विद्यां धनार्थे लभते धनं पुत्रार्थे लभते पुत्रान् मोक्षार्थे लभते गतिम् जपेद् गणपतिस्तोत्रं षड्भिर्मासः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरञ्जकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभासुनाशकं नमामि तं विनायकम् न ते तरातिभीकरं नवोदितार्कभास्वरम् न मत्सुरारिनिर्जरं नताधिकापदुत्तरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरेव वक्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वण प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकात्मकात्मजं मचिन्त्यरूपमन्तहीनमन्तराय कृन्तन
हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योऽन्वहम् प्रगायते प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सुचिरात्। ॐ ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खरपरासी स्मरान्तकः रत्नपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः कंकालः कालसमनः कलाकाष्ठात् तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाले धूम्रलोचनः अभिरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखिः च त्रिलोकपः त्रिनेत्रनयनो डिम्भः शान्तः शान्तजनः प्रियः वटुको बहुवेश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शूरो हरिणिः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करः प्रियबान्धवः अष्टमूर्तिर्निधिश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तशिकेशकः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मण्डे च अन्त्रयज्ञोपवीतवान् जिह्मणो मोहनः स्तम्भे मारणः क्षोभणस्तथा शुद्धनीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बले भुग्बले भुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधे कान्तः कामनी वशे जगद्रक्षाकरोऽनन्तो माया मन्त्रोषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितिवहे ह्रीं ॐ शिवपार्वती संवादे अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः मया ते कथितं देवे रहस्यं सर्वकामदं य इदं पठति स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन् न रोगेभ्यो भयं भवेत् न च मारीभयं किञ्चिन् न च भूतभयं क्वचित् न शत्रुभ्यो भयं क्वचित् प्राप्नुयान् मानवः क्वचित् पातकेभ्यो भयं नैव यः पठे स्तोत्रमुत्तमं मारीभये राजभये तथा चोराग्निजे भये औतपातिके महाघोरे तथा दुःस्वप्नप्रदर्शने बन्धने च तथा घोरे पठे स्तोत्रमनुत्तमं सर्वप्रशममायाते भयं भैरवकीर्तनात् एकादशसहस्रं तु पुरश्चरणमुच्यते यस्त्रिसन्ध्यं पठेद्देवी संवत्सरमतन्द्रितः स सिद्धिं प्राप्नुयादिष्टां दुर्लभामपि मानवः षड्मासं भूमिकामस्तु जपित्वा प्राप्नुयान्महीं राजशत्रुविनाशार्थं पठेन्मासाष्टकं पुनः रात्रौ वारत्रयं चैव
नाशयत्येव शास्त्रवान् जपेन मासत्रयं मर्त्यो राजान् वशमानयेत् धनार्थे च सुतार्थे च दारार्थे चापि मानवः पठेन् मासत्रयं देवे वारमेकं तथा निशे धनं पुत्रं तथा दारान् प्राप्नुयान्नात्र संशयः रोगे रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत तत्तदात्पन्न आपदः निगडैश्चापि बद्धो यः कारागृहनिपातितः शृङ्खलाबन्धनं प्राप्तः पठेच्चैव दिवानिशम् यान् यान् समीहते कामास्तास्तानाप्नोति मानवः अप्रकाशयं परमं गुह्यं न देयं यस्य कश्चिद् शुकुलीनाय शान्ताय ऋजवदम्भवर्जिते दद्यास्तोत्रमिदं पुण्यं सर्वकामफलप्रदं य इदं पठते नित्यं धनधान्यमवाप्नुयात् नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मेरनित्य मायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः विद्यार्थे लभते विद्यां धनार्थे लभते धनं पुत्रार्थे लभते पुत्रान् मोक्षार्थे लभते गतिम् जपेद् गणपतिस्तोत्रं षड्भिर्मासः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरञ्जकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभासुनाशकं नमामि तं विनायकम् न ते तरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं नताधिकापदुत्तरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरेव वक्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वण प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकात्मकात्मजं
मचिन्त्य रूपमन्तहीनमन्तराय चिन्तन हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योन्वहम् प्रगायते प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सुचिरात्